Namaste devotees. Today it is the auspicious day of Parama Ekadashi. Hence, I am chanting a very powerful Lord Vitthala mantra. By listening to this mantra today for complete 108 times, 1000 times more punya phala will be obtained. Negative influences of bad karmas will be removed and financial benefits will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Vitthalaya Namaha. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati Yajna Vidayaka Chetaha Sakala Pratipaksha Sindhu Vadavagnihi. Aparah Krishnavataro Jagati Shri Vitthalo Jayati. यज्ञविदायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः अपरः कृष्णावतारो जगति श्रीविठ्ठलो जयति। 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 यज्ञविदायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः अपरः कृष्णावतारो। जगति श्रीविठ्ठलो जयति। यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः अपरः कृष्णावतारो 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 जगति श्रीविठ्ठलो जयति। यज्ञविधायकचेताः सकलप्रतिपक्षसिन्धुवडवाग्निः। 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 अपरः कृष्णावतारो जगति श्रीविठ्ठलो जयति। यज्ञविधायकचेताः। सकलप्रतिपक्षसिन्धुवडवाग्निः अपरः कृष्णावतारो जगति श्रीविठ्ठलो जयति। यज्ञविधायकचेताः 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 सकलप्रतिपक्षसिन्धुवडवाग्निः अपरः कृष्णावतारो जगति श्रीविठ्ठलो जयति। यज्ञविदायकचेताः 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 सकलप्रतिपक्षसिन्धुवडवाग्निः अपरः कृष्णावतारो। जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः। अपरः कृष्णावतारो जगति श्री विठ्ठलो जयति। यज्ञविधायक चेताः सकल प्रतिपक्ष सिन्धु वडवाग्निः।